अतः पुण्यवाचनप्रयोग भूमिस्पर्शः अम्भूरसि भूमिरस्य दितिरसि विश्वताया विश्वस्य भुवनस्य धरत्री पृथिवीं जच पृथिवीं दत्त गंः पृथिवीं माहिं वंसीः विश्वाधारासि धरणिशेषनागोपरिस्थिता उद्धृतासि वरायेण कृष्णेन शतबाहूना प्रक्षेपः ॐ ओखदयः समवदन्त सोमेन सह राज्ञा जस्मै कृणोति ब्राह्मणस्तगं राजन् पारयामसि कलशस्थापनं मह आजिग्रकलशं मह्या त्वाविशन्तविन्दवः पुनरूर्जा निवृत स्वसा नः सहस्रं दुक्षोरुदार वयस्वती पुनरम विशताद्रैः हेमरूप्यादिसमभूतं तम्रजां सुदृढं नवं कलशं द्योतकलमाशं छिद्रव्राणाविवर्जितं जलपूर्णम् ॐ वरुणस्योताम्बानामसि वरुणसस्काम्बसर्जनीस्थौ वरुणसरितसदान्यसि वरुणसरितसदनमसि वरुणसरितसदनमासीद जीवनं सर्वजीवानां पावनं पावनात्मकं बीजं सर्वोषधीनां च तज्जलं पूरयाम्यहं गन्धप्रक्षेपः केसरागरुकं कूलगणसारसमन्वितम् मृगनाभियुतं गन्धं कलशे प्रक्षिपाम्यहं धान्यप्रक्षिप ॐ धान्यमसि दिनुहि देवान् प्राणायत्वोदानायत्वा व्यानायत्वां दीर्घमनुप्रसितिमायुखे तान् देवो वः सविता हिरण्यपाणिः प्रतिकृपणा त्वच्छिद्रीणपाणिना चक्षुके त्वां महीनां पयोऽसि धान्यौषधिमनुष्याणां जीवनं परमनुसतं निर्मिता ब्रह्मणा पूर्वं कलशे प्रक्षिपाम्यहं सर्वोषधि प्रक्षिप ॐ जा ओख देहि सोमराणेर्हि बहवीः शतविचक्षणाः तासामसी तमोत्तमार काम सगे ओषध्य सर्वृक्षाण तृणगर मलतास्तु दुर्वासर्स संयुक्ता कलशे प्रक्षिपा्य हम निक्षिपा्य दुर्वांकुरा दूर्वाहयं रतसम्पन्ना शतमूला शताङ्कुरा शतं पातकसंहन्त्री कलशे प्रक्षिपाम्यहं पञ्चपल्लवप्रक्षिप ॐ अश्वत्थे वो निखदनं पर्णे वो वतसि वत वसतिष्कृता गोभाज इत्किला अश्वत्थो दुमबरः प्लक्षो चुतन्यग्रोधपल्लवः पञ्चेतान् पल्लवान् अस्मिन् कलशे प्रक्षिपाम्यहं सप्तमृदप्रक्षिप ॐ स्यो न पृथिवीनो भवान् रक्षरानिवेशनि जच्छ जचानह शर्म अश्वस्थना गजस्थान वाल्मीका संगात हदत राजस्थान च चि क्षिपेत फल मिदम दिव्य पवित्र पुण्य दम हारकम हम पापूंजा कलशे प्रक्षिपाम्यहम् पञ्चरत्नप्रक्षेप ॐ परे वा जपतेः कविर्निर्हव्या न क्रमेत दासुखे कनकं कोलिशं नीलं पद्मनागं च मौक्तिकम् एतानि पञ्चरत्नानि कलशे प्रक्षिपाम्यहम् हिरण्यप्रक्षिप ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदा दारपृथिविन्द्यामुतिमाङ्कस्मै देवायः विखापिदे मां हिरण्यगर्भगर्भस्तं हे हेमबीजमविवावसुः अनन्त्यपुण्यफलदं कलशे प्रक्षिपाम्यहम् रुक्तरक्तसूत्रवेष्टि नमः अं सुजातो ज्योतिका वासो यज्ञे विश्वरूपकं संव्ययस्व विभावसो ओं युवा सुसावी आगाश उशन जायम तंदीरा सह कवय उन्नयती साध्यो मनसा दिवज सूत्र कार्पस ब्रम्हण निर्मित पुरा बद्ध जगत वेष्टन मम तेन मं पूर्णपात्रस्थाप नमः ॐ पूर्णा पुनरापत वस्नेव विक्रीणाव इोर्जघं शतक्रतो पीतानां सर्ववस्तूनां सर्वकार्यार्थसाधनं सम्पूर्णकलशो येन पात्रं श्रीफलं तत्कलशोपरिः ॐ तत्त्वा जामि ब्रह्मणा वन्दमानश्च दाशास्ते जजमानो हविर्भिः वरुणेह वरुणेहबूर्षगं समानायुः प्रमोक्षीः न मनो ज्योतिर्जुगदामाजस्य बृहस्पतिर्जग्नमिमान्तनो त्वरिष्टां जण्डगं समिमं दधातु विश्वे देवासंयमादयन्तामॐ प्रतिष्ठ वरुण देवता सुप्रतिष्ठा व्रता सर्वोपचार्थी गंदाक्ष सर्पयामी प्राथयिता नमो नमस्ते प्रभाय सुस्वीताय सुमंगलाय सुचहस्ताय जशासनाय जलानाथय नमो नमस्ते पाशुपाणी नमस्तुभ्यं पदमने जीवनाय कम पुण्यवाचन यवत्म सन्नी दो अवनिकृत चाण्डुमङ्गलकमलकृतस्य शमञ्जलिं शिरसादाय दक्षिणेन पाणिना स्वर्णपूर्णताम्रपूर्णकलशं धारयित्वा वदेयुः ॐ त्रीणिपदा विचक्रमे विष्णुर्गोपादाभ्यः तु धर्माणि धारयन् ॐ त्रीणीतावर देविवन्दनानि तृण्यप्सु तृण्यन्तः समुद्रे उत मे वरुणच्छन् सर्वन् चत्राताहुः परमं जनित्रम् ॐ त्रया देवा एकादशत्रयस्त्रिगंशाः सुरादशः पुरोहिता देवस सवितो सवे देवा देवे रवन्तु माम् ॐ दीर्घा नागानद्योगिर्यः त्रीणि विष्णुपदानि च तेन आयुः प्रमाणेन पुण्यं पुण्याहं दीर्घमाय रस्ति भवन्तु कुर्वन्तु के नाय प्रमाणीना पुण्य पुण्य हम तीन बार माथे पे लगा लीजिए और भूमि पे रख दीजिए इत्याशीवाद मंत्र